Namaste to all. Before starting the Agnihotra, try to make bhavana. Bhavana, in the sense, realizing the presence of Paramatma around us, inside us. Paramatma is witnessing everything. Paramatma is present here in the very moment. Try to focus deeply between the two eyebrows, and in Shant Avastha, try to speak to Paramatma and make bhavana. Hey Paramatma, you are present here. Hey Paramatma, I am your child. I am doing Agnihotra. I know that you are witnessing me. You are present here. You know everything what is happening. And please give me Ashirvad that I should forget this whole world while doing Agnihotra, while doing your Upasana. The world, I don't want to remember anything in this world. I want to remember only you, Hey Paramatma. I will focus on the mantra. I will only focus on the mantra and you, Paramatma. So try to make bhavana. After chanting, I spoke in English, you can speak in your language, Tamil, Hindi, Malayalam, whatever it is. And by focusing between the eyebrows, try to chant Om or Gayatri mantra and establish the presence of Paramatma here. Om, Om, Om. Now I am going to play the audio of Agnihotra, which is a short procedure but very easy to follow. You don't need to read the mantra daily. By listening and following the Veda mantras, you will get these mantras in 1 month to 1.5 months maximum. अथ वैदिकी अग्निहोत्रपद्धतिः अथ आचमनम् ॐ अमृतोपस्तरणमसि स्वाहा ॐ अमृतापिधानमसि स्वाहा ॐ सत्यं यशश्रीर्मयि श्रीः श्रयतां स्वाहा अथ इन्द्रियस्पर्श ॐ वाङ्म आस्येस्तु ॐ नसोर्मे प्राणोस्तु ॐ अक्ष्णोर्मे चक्षुरस्तु ॐ कर्णयोर्मे श्रोत्रमस्तु ॐ बाह्वोर्मे बलमस्तु ॐ ऊर्वोर्म ओजोस्तु ॐ अरिष्टानि मेङ्गानि तनूस्तन्वा मे सह सन्तु अधेश्वरस्तुतिप्रार्थनोपासना ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम ॐ य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः
यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। ॐ यः प्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य एषे यस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। ॐ ये नद्यौरुग्रा पृथिवी च दृढा येन स्वस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयो रयीणाम्। ॐ स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्त्रितीये धामन्नध्यैरयन्त। ॐ अग्नेनयसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। इतीश्वरस्तुतिप्रार्थनोपासना। अथ अग्निसमिन्थन। ॐ भूर्भुवस्व। अथ अग्नि प्रज्वालनम्। ॐ भूर्भुवस्वर्द्यौरिव भूम्ना पृथिवीव वरिम्ना तस्यास्ते पृथिवी देवयजनि पृष्ठेऽग्निमन्नादमन्नाद्यायादधे। ॐ उद्बुध्यस्वाग्नि प्रतिजागृहि त्वमिष्टापूर्ते संसृजेधामयं च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत। अथ समिदाधानम्। ॐ अयन्तयिध्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा इदमग्नये जातवेदसे इदन्न मम। ॐ समिधाग्निं दुवस्यत घृतैर्बोधयतातिथिम् आस्मिन् हव्याजुहोतन। ॐ सुसमिद्धाय शोचिषे घृतं तीव्रं जुहोतन अग्नये जातवेदसे स्वाहा इदमग्नये जातवेदसे इदन्न मम। ॐ तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचाय विष्ठ्य स्वाहा इदमग्नयिङ्गिरसे इदन्न मम। अथ पञ्चघृताहुतयः। ॐ अयन्तयिध्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्तयिध्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा इदमग्नये जातवेदसे इदन्न मम। ॐ
अयन्त इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समीधय स्वाहा इदमग्नये जातवेदसे इदन्न मम ॐ अयन्त इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समीधय स्वाहा इदमग्नये जातवेदसे इदन्न मम ॐ अयन्त इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समीधय स्वाहा इदमग्नये जातवेदसे इदन्न मम अथ जलप्रोक्षणम् ॐ अदितेऽनुमन्यस्व ॐ अनुमतेऽनुमन्यस्व ॐ सरस्वत्यनुमन्यस्व ॐ देवसवितः प्रसुवयज्ञम् प्रसुवयज्ञपतिम् भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वाचन्नस्वदतु अथ आघारावाज्यभागाहुतयः ॐ अग्नये स्वाहा इदमग्नये इदन्न मम ॐ सोमाय स्वाहा इदं सोमाय इदन्न मम ॐ प्रजापतये स्वाहा इदं प्रजापतये इदन्न मम ॐ इन्द्राय स्वाहा इदमिन्द्राय इदन्न मम अथ प्रातःकालिकाहुतयः ॐ सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा ॐ सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ॐ ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा ॐ सजोर्देवेन सवित्रा सजोरुषसीन्द्रवत्या जुषाणः सूर्यो वेतु स्वाहा अथ सायङ्कालिकाहुतयः ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा ॐ अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा ॐ स्वाहा ॐ सजोर्देवेन सवित्रा सजोरात्र्यन्द्रवत्या जुषाणो अग्निर्वेतु स्वाहा अथ व्याहृत्याहुतयः ॐ भूरग्नये प्राणाय स्वाहा इदमग्नये प्राणाय इदन्न मम ॐ भुवर्वायवे पानाय स्वाहा इदं वायवे पानाय इदन्न मम ॐ स्वरादित्याय व्यानाय स्वाहा इदमादित्याय व्यानाय इदन्न मम ॐ भूर्भुवस्वरग्निवाय्वादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा इदमग्निवाय्वादित्येभ्यः प्राणापानव्यानेभ्यः इदन्न मम ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरों स्वाहा ॐ
यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्निमेधाविनं कुरु स्वाहा ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव स्वाहा ॐ अग्नेनयसुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान् ते नम उक्तिं विधेम स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा ॐ अथ स्विष्टकृताहुतिः ॐ यदस्य कर्मणोऽत्यरेरिचं यद्वा न्यूनमिहाकरम् अग्निष्टत्स्विष्टकृद्विद्यात् सर्वं स्विष्टं सुहुतं करोतु मे अग्नये स्विष्टकृते सुहुतहुते सर्वप्रायश्चित्ताहुतीनां कामानां समर्थयित्रे सर्वान्नः कामान् समर्थय स्वाहा इदमग्नये स्विष्टकृते इदन्न मम ॐ स्वाहा इदं प्रजापतये इदन्न मम अथ शान्तिमन्त्र ॐ द्यौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ शान्तिः शान्तिः शान्तिः